नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि उदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति शान्ति शान्तिः। श्रीक्षररूपं वाक्सन्धिः जिह्वा सन्तानम् इत्यध्यात्मम् इति वामगादहुङ्गिताः एवमेतामगादहुङ्गिता यात्याथा वेदा सन्दीयते प्रजया वसुभिः ब्रह्मवक्षसेन अन्नाद्येन सुवर्गेण लोकेन यत्सन्दशां वृषभो विश्वरूपः स्वाहा तेषां तस्य भूतानि स्वाहा तन्भावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सरस्वधाके निपकापं द्वयमृजे स्वाहा यदा भद्रवचायन्ति यदा मासाहर्जरम् एवं मां ब्रह्मचारिणः नातरायन्तु सर्वतः स्वपूरिति शामानि सुभजति यजोगुंसि महैति ब्रह्म ब्रह्मणामा वसर्वे महीयन्ते पूरिति मयि प्राणः उभयित्यवानः सुभरिति व्यानः महैत्यन्नः अन्येन वा वसर्वे प्राणामहीयन्ते तावायेताश्शतस्रस्रदुन्द्राः सायन्ति ओमिति शस्त्राणि सपुंसन्ति ओमिद्यत्पर्यत्प्रतिगृणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाः मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च श्रद्धया ध्येयम् अश्रद्धया ध्येयम् श्रिया ध्येयम् प्रिया ध्येयम् धिया ध्येयम् संविदा ध्येयम् अत यदि ते कर्मविचिकित्सा वा विचिकित्सा वा स्यात् एकत्र ब्राह्मणाः संवर्गिणः युक्ता आयुक्ताः अलुक्षा धर्मकामास्युः यदा ते तदा तन्त्रवर्तेताः